नमः सर्वेभ्यः अस्माकं योगनिष्ठजीवनम् इति वर्गे भवतां सर्वेषां स्वागतम्। अद्य किं वक्तुमिच्छामि इति चेत् मनुष्यजीवनस्य एकमेव कर्तव्यम् अस्ति, तदस्ति हरेः भजनं। तर्हि अत्र प्रतिसञ्चरधारायां यः जीवः अस्ति तत्र पशुरूपेण वा पक्षिरूपेण वा तत्र क्रमेण अग्रगमनं भवति, अनन्तरं मनुष्यस्य उत्पत्तिः भवति इति वयं जानीमः। तर्हि पशुजीवने मनसः सम्पूर्णतया विकासः न जातः, तर्हि ततः अग्रे सङ्घर्षात् विकासः भवति इति वयं जानीमः। तर्हि प्रारम्भिकस्तरे किम् अस्ति इति चेत् जडमेव अस्ति। तर्हि प्रारम्भिकस्तरे जडम् अस्ति, तर्हि तत्र गुणप्रभावेन तस्मात् जीवस्य आविर्भावः, तादृशजीवे अणुमनः अपि वर्तते। यदा सङ्घर्षः भवति तदानीम् अग्रगतिः भवति। तर्हि अत्र विवक्षा का इति चेत् मैण्ड् इस् अ क्रियेशन् आफ् मैटर् एण्ड् मैटर् इस् अ क्रियेशन् आफ् कास्मिक् मैण्ड्। परमपुरुषस्य मनसः जडस्य उत्पत्तिः भवति। तर्हि जडे एव पुनः पारस्परिकसङ्घर्षात् तत्र जीवस्य आविर्भावः। तर्हि यदा जीवस्य आविर्भावः भवति तर्हि मनसः अपि प्रकटीकरणं भवति। तर्हि अत्र तस्मिन् सन्दर्भे एकं वक्तुमिच्छामि। किमिति चेत् एतादृश अस्माकं क्रमशः विकासः भवति, परमात्मातः क्रमशः विकासः भवति। तर्हि परमात्मनि याः सम्भावनाः सन्ति, याः शक्तयः सन्ति परमात्मनि, तादृशसम्भावनाः मनुष्येषु अपि सम्भवन्ति। तत्र कोऽपि जीवः तुच्छः नास्ति, हीनः नास्ति, दीनः नास्ति, अधमः नास्ति। परन्तु किम् अस्ति इति चेत् तत्र खेदस्य विषयः कः इति चेत् मनुष्ये यादृशसामर्थ्यं वर्तते तत्र अधिकाधिकसामर्थ्यस्य प्रयोगः एव न भवति। इत्युक्ते 100% सामर्थ्यं वर्तते चेत् तस्मात् केवलं 2% अथवा 2% सामर्थ्यस्य एव प्रयोगः भवति। 90% यद् सामर्थ्यं वर्तते तत्तु तस्य प्रयोगः एव न क्रियते अस्माभिः। अनन्तरं 8% यद् सामर्थ्यं वर्तते तस्य दुरुपयोगं कुर्मः वयम्। इदानीं जगति ये मनुष्याः स्वस्य स्वस्य क्षेत्रे बहु प्रगतिं कृतवन्तः, उन्नतिं प्राप्तवन्तः, तेषामपि केवलं 2% सामर्थ्यस्य प्रयोगेन एव एतादृशं लाभदायकम् अस्ति अथवा साफल्यं प्राप्तं। परन्तु अस्माकम् इतोपि सामर्थ्यं वर्तते, 90% सामर्थ्यं अस्ति, अपि च 8% सामर्थ्यं तस्य दुरुपयोगः अपि जायते इति कृत्वा अस्माकं बहु सामर्थ्यस्य प्रयोगः एव न भवति। तर्हि अस्माभिः तादृशसामर्थ्यस्य प्रयोगार्थं प्रयत्नशीलाः वयं भवामः। प्रयत्नशीलाः भवामः चेत् तदानीं यादृशसामर्थ्यम् अस्माकं गुप्तरूपेण अस्ति, गाढरूपेण अस्ति, तत्र तादृशसामर्थ्यस्य प्रयोगः शक्यते। तदर्थम् अस्माभिः यतनीयं। तदर्थम् एव अत्र योगनिष्ठजीवने वयं वदामः तत्र आहारस्य परिवर्तनं, निर्जल उपवासः, एतत् सर्वं यद् वदामः तत्र आदौ जनाः वदन्ति मया न शक्यते इति वदन्ति। परन्तु अस्मासु एतादृशसामर्थ्यम् अवश्यं वर्तते, वयं न जानीमः। तर्हि एतादृशसामर्थ्यानां प्राप्त्यर्थम् अथवा प्रयोगार्थं वयं यत्नशीलाः भवामः चेत् तदानीं वयं ब्रह्म एव भवामः, ब्रह्मविद् ब्रह्म एव भवति। तर्हि
तत्र परमात्मनि यादृशसामर्थ्यं वर्तते तादृशसामर्थ्यम् अस्मासु अपि वर्तते। तदर्थम् अस्माभिः यत्नः करणीयः। इदानीं तत्र मया उक्तं तत्र जडात् एव जीवस्य आविर्भावः, जडं तु परमात्मतः एव आविर्भूतम् इति मया उक्तम्। यादृशभोजनं वयं कुर्मः, मनुष्यः यादृशभोजनं करोति तदनुगुणं तस्य स्थूलशरीरं भवति। तर्हि स्थूलशरीरं यादृशं भवति तदनुगुणं मनः भवति। अतः अस्माकं खाद्यं बहु मुख्यं वर्तते। अस्माकं व्यवहारे संयमः आवश्यकः। यत्किमपि लभ्यते अस्माकं पुरतः तद् वयं खादामः चेत् तस्य प्रभावः अस्माकं शरीरे भवति। यदा शरीरे भवति तर्हि शरीरे ये कोशाः सन्ति तेषु अपि अस्माकं खाद्यस्य प्रभावः भवति। यद्यपि मनः सूक्ष्मं वर्तते मनः, तथापि मनसः उत्पत्तिः तु जडात् एव भवति। तर्हि यदि मनुष्यः केवलं अत्र वृत्ति अनुगुणं यदा कार्यं करोति तत्र मनुष्यस्य प्रगतिः तत्र संघर्षेण जातः। पशुतः अथवा सस्यतः अस्माकं प्रगतिः जातः इति कृत्वा अस्मासु पशुव्यवहारः बहु प्रचलितः अस्ति। तर्हि केवलं तदनुगुणमेव वयं व्यवहारं कुर्मः, स्वतन्त्रतया चिन्तनं न कुर्मः, विचारं न कुर्मः, तदानीम् अस्माकं मनः भवति पशुमनः। यस्मिन् शरीरे पशुमनः वर्तते तर्हि तादृशः पुरुषः पशुः एव भवति। तर्हि क्रमेण किं भवति इति चेत् एतादृश पशुव्यवहारमेव मनुष्यः करोति चेत् तदानीं शनैः तत्र किं भवति इति चेत् तस्य मनः सम्पूर्णतया पशुमनः भवति। यदा पशुमनः भवति तदानीं तादृशमनः मनुष्यशरीरे तस्य तत्र अड्जस्ट्मेण्ट् न भवति। इत्युक्ते यथा तत्र सङ्गणकमस्ति, सङ्गणके यादृश चिप् आवश्यकं तादृशं स्थापयामः चेदेव तत् सङ्गणकं सम्यक्तया कार्यं करोति। एवं मनुष्ये यादृशमनः आवश्यकं तादृशमनः अस्ति चेदेव मनुष्यः अग्रगतिं प्राप्तुं शक्नोति। परन्तु यदा मनसः अधोगतिः जायते तदानीं तादृशमनः तस्मिन् शरीरे स्थातुं न शक्नोति, यतोहि तयोः साम्यं न भवति। तदानीं किं भवति इति चेत् अग्रिमजन्मनि इदानीं मनः पशुमनः अस्ति, तर्हि अग्रिमजन्मनि तत्र मानवशरीरं मनुष्यशरीरं न लभ्यते। यतोहि पशुमनः अस्ति चेत् तत्र पशुशरीरे एव तस्य सम्यक्तया कार्यं भवितुम् अर्हति। अतः अग्रिमजन्मनि तत्र पशुशरीरे एव तस्य जन्म भवति। तर्हि पुनः तादृशसङ्घर्षे सः जीवः प्रयत्नं करोति, प्रयत्नं कृत्वा पुनः उन्नतिं प्राप्नोति। यदा मनः पुनः सूक्ष्मं भवति तदानीम् अग्रे कदाचित् तत्र मनुष्यशरीरं लभ्यते। पुनः तस्मिन् मनुष्यशरीरे पशुवत् व्यवहारः अस्ति चेत् पुनः मनसः अधोगतिः भवति। पुनः एवं रीत्या चक्रं भवति, पुनः एतादृशचक्रं भवति। परन्तु यदा तत्र मनुष्यशरीरं लब्धं, मनः तु पशुमनः अस्ति, परन्तु तत्र परमात्मनः कृपातः अस्माकम् अन्तश्चक्षुः उद्घाटितं चेत् तदानीं तत्र मनसि सङ्घर्षः भवति परमात्मनः प्राप्त्यर्थम्, इण्टेलेक्चुवल् क्लाश् भवति। तदानीं किं भवति इति चेत् क्रमेण मनसः विकासः भवति, विवेकस्य जागरणं भवति, विचारस्य जागरणं भवति। तदानीं तत्र मनः इदानीं पशुमनः न भवति, तत्र मनसः वर्धनं भवति। इदानीं मनः स्वतन्त्रं भवति, विचारस्य सामर्थ्यं भवति। तर्हि आदिमस्तरे तु मनुष्यस्य मनः पशुमनः। यदा सङ्घर्षेण अग्रगतिः भवति तदानीं परमात्मनः प्राप्त्यर्थम् इच्छा भवति, तदर्थं यत्नः अपि भवति। तदानीम् इदानीं तत्र मनः मनुष्यमनः भवति, तत्र विचारसामर्थ्यं वर्तते। यदि तस्यां दशायां यदि अग्रगतिः
भवति चेत् तत्र तृतीयस्तरे मनः देवमनः भवति, मनः देवमनः भवति इति आहत्य तत्र त्रयः स्तराः सन्ति। प्रथमस्तरे पशुमनः, द्वितीयस्तरे मनुष्यमनः, तत्र स्वतन्त्रं मनः उद्भवति। तृतीयं स्तरे दिव्यभावः आयाति, मनः देवमनः भवति। तर्हि यदा मनुष्यमनः लब्धः तदानीं साधनार्थं सः मनुष्यः यत्नं करोति। तर्हि यदा तस्यां भावे सः प्रतिष्ठितः, तस्मिन् भावे सः प्रतिष्ठितः भवति, पुनः पुनः इतोपि अधिकसाधनां करोति, निस्वार्थजनसेवाम् अपि करोति, तदानीं सः दिव्यः भवति, सः देवः भवति। तर्हि तादृशदिव्यभावे सः प्रतिष्ठितः अस्ति चेत्, परमात्मनि सः समर्पितम् अस्ति चेत्, तदानीं सः स्वयं परमपुरुषः भवति। तदर्थम् अत्र एकः श्लोकः अस्ति, सर्वे च पशवः सन्ति तलवत् भूतले नराः, तेषां ज्ञानप्रकाशाय वीरभावः प्रकाशितः, वीरभावं सदा प्राप्य क्रमेण देवता भवेत्। पुनः वदामि, सर्वे च पशवः सन्ति तलवत् भूतले नराः, तेषां ज्ञानप्रकाशाय वीरभावः प्रकाशितः, वीरभावं सदा प्राप्य क्रमेण देवता भवेत्। तर्हि प्रथमस्तरे यः मनुष्यः पशु अस्ति तस्य संस्काराः अपि पशुवत् भवन्ति। इदानीं तस्याम् अवस्थायां तस्य मनसः विकासः न जातः, तर्हि सः पशुवत् भवति। यदा पुनः सङ्घर्षं करोति तदानीं विवेकविचारस्य जागरणं भवति, स्वतन्त्रमनः लभ्यते, तदानीं वीरभावः प्रकाशितः भवति, मनुष्ये वीरभावः प्रकाशितः भवति। यदा वीरभावं सदा प्राप्य, क्रमेण वीरभावं प्राप्य तस्मिन् एव स प्रतिष्ठितः यदा भवति, तदानीं सः देवता भवति। तर्हि यदि अद्य पुरुषः पतितः अस्ति, गृणितः अस्ति, पशुगतस्वभावः अस्ति, परन्तु तस्मिन् सामर्थ्यम् अस्ति, साधनां कृत्वा देवता भवितुं तस्मिन् सामर्थ्यं वर्तते। एतदेव मया यदुक्तं, तस्मासु तत्र बह्व्यः सम्भावनाः सन्ति। परमात्मनि यादृशसम्भावनाः शक्तयः सन्ति, तादृशसम्भावनाः शक्तयः अस्मासु अपि सन्ति। यदा वयं प्रयत्नं कुर्मः तदानीं देवः अपि भवितुम् अर्हामः। तर्हि प्रत्येकं मनुष्यस्य भविष्यः उज्ज्वलः अस्ति। प्रत्येकस्मिन् मनुष्ये सामर्थ्यम् अस्ति अग्रगतिं प्राप्तुम्। अतः वयं प्रयत्नशीलाः भवामः अग्रगतिं प्राप्तुं। तर्हि अस्माकं समाजे, अस्माकं दृष्ट्या कोऽपि पुरुषः पापी अस्ति, कोऽपि पुरुषः पुण्यवान् अस्ति, एतादृशभेदभावः अस्माकं दृष्टौ भवति, समाजे एतादृशभेदभावः भवति। परन्तु परब्रह्मणः दृष्ट्या सर्वे समानाः। तस्य दृष्ट्या कोऽपि साधुः नास्ति, कोऽपि पापी नास्ति। इत्युक्ते तत्र सर्वे तु तस्मात् एव आविर्भूताः। तेषां कुव्यवहारात् कुसंस्काराः सन्ति तेषु, तथापि परमात्मनः दृष्ट्या सर्वे समानाः। कोऽपि पशुः भवितुमर्हति, कोऽपि देवः भवितुमर्हति। मनुष्ये यादृशभावना तद्वत् सः भवति, परन्तु परमात्मनः दृष्ट्या सर्वे तु समानाः। यदि कोऽपि पुरुषः मनुष्यशरीरं प्राप्य अन्तः मनः तु पशुवत् अस्ति चेत् तस्य परमपुरुषः अस्ति पशुपतिः। तस्य परमात्मा अस्ति पशुपतिः, पशूनां पतिः। इत्युक्ते इदानीं मनुष्याः पशुवत् व्यवहरन्ति चेत् तर्हि परमात्मा तादृशपुरुषैः सह, तादृशमनुष्यैः सह अपि परमात्मनः सम्बन्धः वर्तते, सः भवति पशुपतिः। तर्हि इदानीं यदा प्रथमस्तरात्
कोऽपि यस्य अन्तःचक्षुः उद्घाटितं सः साधनायां प्रवेशं प्राप्नोति, तत्र परमात्मानं प्रति भक्तिभावः जागरितः भवति, तर्हि तस्य इदानीं तस्मिन् वीरभावः प्रकाशितः अस्ति। वीरभावः प्रकाशितः अस्ति। यदा वीरभावः प्रकाशितः अस्ति तर्हि तत्र तस्मिन् ईश्वरं प्रति प्रेमभावः जागरितः भवति, तस्मिन् शक्तिः अपि वर्धते। तर्हि परमात्मनः कृपया सः पुरुषे वीरभावः लभ्यते। इदानीं तादृशपुरुषेण सह अपि परमात्मनः सम्बन्धः वर्तते। तर्हि तादृशपुरुषस्य कृते परमात्मा भवति वीरेश्वरः, वीराणाम् ईश्वरः। प्रथमस्तरे तु पशुपतिः आसीत्, इदानीं सः तु वीरेश्वरः अस्ति। यदा तत्र साधनायाम् अग्रगतिः भवति, विवेकस्य विचारस्य जागरणं भवति, तस्मिन् विवेके विचारे सः प्रतिष्ठितः भवति, तदानीं सः देवता भवति। एतत् सर्वं तु परमात्मनः कृपया एव भवति। तर्हि यदा देवभावः जागरितः भवति तदानीम् अपि परमात्मनः सह तस्य पुरुषस्य, तस्य मनुष्यस्य सम्बन्धः वर्तते। तर्हि तादृशपुरुषाणां कृते परमेश्वरः कथं भवति इति चेत् सः भवति महादेवः, देवानां देवः इति कृत्वा प्रत्येकस्मिन् जीवे परमात्मा वर्तते। प्रत्येकेन किं जीवेन परमात्मनः सम्बन्धः वर्तते एव। तर्हि पशुपतिरूपेण सम्बन्धः भवेत् अथवा वीरेश्वररूपेण सम्बन्धः भवेत् अथवा महादेवरूपेण सम्बन्धः भवेत्, यस्मिन् कस्मिन् स्तरे वयं स्मः तदनुगुणं तत्र परमात्मनः सम्बन्धः प्रत्येकं जीवेन सह सम्बन्धः वर्तते। यदि अधमस्तरे वयं स्मः तदानीं पशुपतिः, यदा किञ्चित् अग्रगतिः भवति, वीरभावः अस्ति चेत् वीरेश्वरः, इतोपि अग्रगतिः भवति चेत् तदानीं महादेवः। तर्हि यदा दिव्यभावे कोऽपि प्रतिष्ठितः भवति, यदा मनुष्यः देवः भवति, दिव्यभावे प्रतिष्ठितः भवति चेत् तदानीं सः पुरुषः, सः मनुष्यः अन्ततो गत्वा परमात्मा एव भवति, परब्रह्म एव भवति। यदा दिव्यभावे प्रतिष्ठितः भवति तदानीं सः परमात्मा भवति। अतः अस्माभिः साधना करणीया, अग्रगतिः प्राप्तव्या। तर्हि अस्माकं भूतकाले यत्किमपि जातं तस्य विषये चिन्तनं न करणीयम्। इदानीम् अतीतकालः तु गतः, तर्हि तस्य विषये चिन्तनेन कोऽपि लाभः नास्ति। इदानीम् अग्रगत्यर्थं यद्यपि पूर्वकाले मया पापं कृतं, परन्तु इदानीं मम चक्षुः उद्घाटितम् इति कृत्वा अग्रगत्यर्थम् अहम् इदानीं प्रयासं करोमि। पूर्वं यत्किमपि जातं तस्य विषये चिन्ता नास्ति। तर्हि इदानीं परमात्मानं प्रति आत्मसमर्पणं कृत्वा शरणागतिभावं प्राप्य वयम् अग्रगतिं प्राप्तुं शक्नुमः। तर्हि यदा साधनाद्वारा परमात्मानं प्रति प्रेमभावः जागरितः भवति तदानीं सर्वं लब्धम्। प्रेमभावः यदा जागरितः भवति तदानीं सर्वं लब्धं। तर्हि तत्र यः ब्रह्मवित् अस्ति सः ब्रह्म एव भवति, ब्रह्मवित् ब्रह्म एव भवति। तर्हि इदानीम् अत्र क्रमेण अस्माकं विकासः जायमानः अस्ति। अतः तत्र अन्ततो गत्वा किं वक्तव्यम् इति चेत् अस्माकं यद् सामर्थ्यं वर्तते, सम्पूर्णसामर्थ्यं वर्तते, तस्य प्रयोगः अस्माभिः न क्रियते। तर्हि तादृशसम्पूर्णसामर्थ्यस्य प्रयोगार्थम् अस्माभिः यत्नः करणीयः। क्रमेण अस्माकं विकासः भवति। पशुव्यवहारात् पशुमनः यदस्ति प्रथमस्तरे, तदनन्तरं मनुष्यमनः, तदनन्तरं दिव्यमनः भवति। यदा दिव्यमनसि वयं प्रतिष्ठितः भवामः तदानीं मानसातीताः वयं भवामः। इत्युक्ते तत्र अन्ततो गत्वा अस्माभिः तीव्रभक्तः यदा वयं भवामः तदानीम् अग्रगतिः
अवश्यं भवति। तव तत्त्वं न जानामि, कीदृशो असि महेश्वरः, यादृशो असि महादेवः, तादृशाय नमो नमः। इत्युक्ते परमात्मनः सम्पूर्णतत्त्वं वयं ज्ञातुं न शक्नुमः। भवान् कीदृशः अस्ति इति अहं न जानामि, तव तत्त्वम् अहं सम्पूर्णतया न जानामि। भवान् कीदृशः असि इति, त्वं कीदृशो असि इत्युक्ते अत्र त्वम् इति वदति। अत्र त्वम् इत्युक्ते तत्र प्रेमभावः, प्रीतिभावः, इत्युक्ते कोऽपि दूरे कोऽपि नास्ति, मम पार्श्वे अस्ति, मम पुरतः अस्ति परमात्मा। त्वं कीदृशः असि महेश्वरः इति अहं न जानामि, यादृशो असि महादेवः, तादृशाय नमो नमः। भवान् कीदृशः अस्ति इति अहं न जानामि, तथापि भवान् यत्किमपि भवतु नाम, तथापि तादृशपुरुषाय नमो नमः इति अत्र श्लोकस्य विषयः अस्ति। अस्तु, तर्हि अत्र एवम् उक्त्वा अस्माकं करपत्रं प्रति गच्छामः। मनुष्याः लोके कथं भवेयुः इत्येव विचारः प्रवर्तमानः अस्ति। अस्माभिः किम् उक्तम् आसीत् इति चेत्, तत्र मनुष्यजन्मनि यत्किमपि कर्म वयं कुर्मः तस्य तु प्रतिफलनं भवति, कर्मफलम् अवश्यं भवति। यत् कर्म कुर्मः तस्मात् संस्काराः भवन्ति। तादृशसंस्कारात् मुक्तिः कदा भवति इति चेत् आध्यात्मिकजीवने अग्रगतिः भवति चेदेव तत्र तस्मात् मुक्तिः भवितुम् अर्हति। संस्काराः नष्टाः भवन्ति, परन्तु यावत्पर्यन्तम् अहमेव कर्ता, अहमेव भोक्ता इति व्यवहारं वयं कुर्मः, तावत्पर्यन्तम् अस्माकं पूर्वजन्मसंस्काराणां प्रतिफलनम् अवश्यं भवति। अस्माभिः अवश्यं भोक्तव्यं, कर्मफलानां भोगः अवश्यं भवति, तस्मात् मुक्तिः नास्ति। परन्तु केचन जनाः प्रयत्नं कुर्वन्ति, तत्र कर्मफलानां नाशार्थं प्रयत्नं कुर्वन्ति। तत्र किमस्ति, तत्र तन्त्राणां प्रयोगं कुर्वन्ति, गृहशान्तिं कुर्वन्ति, बहु किमपि कुर्वन्ति। तेन किं भवति इति चेत्, तत्र कर्मफलस्य भोगः तत्र समयस्य एव परिवर्तनं भवति। शीघ्रं कर्मफलस्य प्राप्तिः भवति अथवा किञ्चित् कालान्तरेण कर्मफलस्य प्राप्तिः भवति। अतः वयं चिन्तयामः कर्मफलस्य प्राप्तिः नास्ति इति वयं चिन्तयामः, परन्तु तथा नास्ति। यद् कृतं तस्य कर्मफलं भवति, तस्य भोगः अस्माभिः अवश्यं कर्तव्यम् एव। एतादृश गृहशान्त्या वा अन्यमार्गेण, तन्त्रमार्गेण वा तस्य सम्पूर्णतया कर्मफलानां नाशः न भवति। यथा कोऽपि अधमर्णः अस्ति, तेन ऋणं स्वीकृतं चेत् इदानीं 100 रूप्यकाणि तेन ऋणं स्वीकृतं चेत्, तेन यथा तत्र उत्तमर्णः अस्ति, तेन यथा उक्तं तदनुगुणं तेन प्रति दातव्यं भवति ऋणं। परन्तु इदानीं यदि उत्तमर्णः वदति, ओ एवं मास्तु, प्रत्येकस्मिन् दिने 1 रूप्यकं ददातु, अथवा एवं रीत्या तत्र कालस्य परिवर्तनं करोति, तेन तत्र किञ्चित् लाभदायकम् अस्ति। परन्तु अन्ततो गत्वा तादृशपुरुषेण येन ऋणं स्वीकृतं, तेन तु अन्ततो गत्वा 100 रूप्यकाणि प्रतिदातव्यम् एव, तस्मात् तु मुक्तिः नास्ति। एवं यदा अस्माभिः कर्म क्रियते तस्मात् फलम् अवश्यं लभ्यते, तादृशफलस्य भोगः अस्माकम् अवश्यं भवति। अतः एतादृशगृहशान्त्या अथवा अन्यमार्गेण तस्य सम्पूर्णतया नाशः भवितुं नार्हति इति अत्र एतावता अस्माभिः दृष्टमासीत्। इदानीं ततः अग्रे वयं गन्तुं शक्नुमः।
भगिनी पठति वा? आर्ये कस्मिन् पाठे पशुपतिः वीरेश्वरः महादेवः अस्ति? एतद् मया श्रुतम् इति कृत्वा मया उक्तं, मया महोदयतः श्रुतमासीत् इति कृत्वा मया उक्तम्। ओहो, अस्तु भगिनी। अपि भवती उक्तवती जीवे ये परमात्मा अस्ति, जीव अपि परमात्मा एव अस्ति, तो इति पिण्डे पिण्डे ब्रह्माण्ड इति उक्ति अस्ति। आमां सत्यं, वयं जानीमः खलु परमात्मा एव सामग्री अस्ति इति वयं जानीमः। अस्तु पठामि। यथा ग्रहशान्तेः साहाय्येन प्रतिक्रियाणाम् अनुभव अवधेः वर्धनं सम्भवति, तथा अस्याः प्रतिक्रियाणाम् अनुभवाधे मीन् अनुभव अधि किमस्ति? अनुभव अवधे, अनुभवादेः, अवधिः इति अवधि षष्ठी अस्ति, अनुभव अवधि, न्यूनीकरणम् अपि सम्भवति। यथा ग्रहशान्ते साहाय्येन प्रतिक्रियाणाम् अनुभव अवधेः वर्धनं सम्भवति, तथा अस्याः प्रतिक्रियाणाम् अनुभव अवधेः न्यूनीकरणं सम्भवति। अवगच्छामि। यथा उदाहरणत्वेन केचन जनाः प्रतिक्रियाणाम् अनुभवस्य पद्धतिं परिवर्तयितुं भिन्नानि शिलानि यथा नीलमण्यादीनि धारयन्ति। सम्भवति यत् एतेन कश्चन धनभाग्ययोगे पुरस्कारं प्राप्य भाग्यं प्राप्नुयात्, अथवा स्वस्य नियोगे पदोन्नतिं प्राप्तुं शक्नोति। अनेन जनानां विश्वासः भवति यत् एतत् सर्वग्रहशान्तिकारणात् अभवत् इति, परन्तु वस्तुतः तथा नास्ति। भाग्यम् अथवा स्वस्य कर्मणां परिणामस्य अनुभवस्य परिमाणं न परिवर्तयितुं न च निवारयितुं शक्यते। परेषां सुखप्रदानि कर्माणि स्वस्य कृते समानपरिमाणे मानसिकरूपेण सुखं जनयन्ति इति पूर्वं व्याख्यातम्। सुखस्य आनन्दस्य च अनुभवस्य परिमाणं परिवर्तयितुं न शक्यते। केवलं तस्य सुखस्य आनन्दस्य च अनुभवाय आवश्यकः समयः वर्धयितुं न्यूनीकर्तुं वा शक्यते। पुनः 50-100 रूप्यकाणि क्षेपस्य उदाहरणं गृहीत्वा वयं पश्यामः। मासे प्रतिदिनं 5 रूप्यकाणां मूल्येन व्ययितुम् अभिप्रेतं यत् धनं, तत् एकस्मिन् दिने व्ययस्य अवधिं लघ्वीकृत्य मासस्य शेषाणां 29 दिनानां कृते किमपि अत्यक्त्वा व्ययीकर्तुं शक्यते। गृहशान्तिद्वारा भाग्यपरिवर्तनस्य सदृशम् अस्ति। यथा उदाहरणत्वेन कश्चन पुरुषः 100 रूप्यकाणि धनभाग्ययोगेन पुरस्काररूपेण नीलरत्नस्य प्रभावात् प्राप्नोति। एतद् धनं तु तस्य पुरुषस्य एव धनम् अस्ति, यत् दीर्घकालं यावत् लघुभागेषु प्राप्तुं निर्धारितम् आसीत्। एतद् धनम् एकस्मिन् भागे प्राप्यते, शेषभागेषु किमपि न अवशिष्यते। सद्य एव महतीं राशिं प्राप्य कश्चन विश्वासं करोति यत् ग्रहशान्त्या अथवा नीलरत्नस्य धारणेन भाग्यं परिवर्तितुम् इति। अस्मिन् परिच्छेदे यथा वयं गतसप्ताहे पठितवन्तः यत् कर्मस्य प्रक्रिया अस्ति, कर्मणः प्रक्रिया अस्ति या कर्मफल अस्ति, तत् जीवे एव भोक्तव्यं भवति। अन्य कोऽपि तस्य न कर्तुं शक्नोति। अपि भवत् प्रयासः करोति, यथा उपासना, कर्म, यज्ञ, याग वा अत्र नीलमणि इति दर्शयति, केऽपि मणिप्रयोगः कृत्वा यथा
ज्योतिष वदन्ति इति यदि भवत् धारयतु तो तस्य भाग्यस्य परिवर्तनं भवति इति यदि करोति तो गृहशान्ति अस्माभिः इति ज्योतिष वदति गृहस्य नक्षत्र इति समीचीनं दिशायां नास्ति अथ कोऽपि पीडा वा दुःख शारीरिक मानसिक वा इति व्यवस्थे इति अस्ति तो इति तस्य तत् पलायितुं वयं तान्त्रिक वा अन्यानि प्रयासं कुर्मः किन्तु कोऽपि प्रयत्नः कुर्मः किन्तु यत् अस्माभिः भोक्तव्यं भवति इति शनैः शनैः भवति वा यथा पूर्वं त्वरित भवति या मन्दं भवति इति तु आगच्छति एव तो यत् वयं प्रयासं कुर्मः अत्र दत्तमस्ति तस्य पूर्णतया शान्तं न भवति किन्तु तस्य किञ्चित् प्रभावः इति न्यूनं भवति किन्तु सम्पूर्णतया तस्य प्रभावः न अपगच्छति इति अस्ति अनुभवस्य तस्य यत् कर्मफलस्य परिमाणम् अस्ति तत् अस्माभिः एव भोक्तव्यं भवति समानपर्याये मानसिकरूपेण सुखं जनयति इति पूर्वम् आसीत् तो इति मनुष्य इति मन्यते कि यत् अहम् इति कर्म कृतवान् कर्मकाण्ड यत् वयं वदामः या उपासना वा नीलमणि इति गृहीतवान् तस्य कारणेन मम भाग्यस्य परिवर्तनं अभवत् इति यत् इस्य परिमाणम् अस्ति कारणं कि अहं नीलमणि इति स्वीकृतवान् इति सः मन्यते किन्तु इति तु नास्ति सुखस्य आनन्दस्य अनुभवस्य परिमाणं इति अस्माभिः न परिवर्तनं कर्तुं शक्यते सुखस्य वा आनन्दस्य यत् भागं यत् कर्म प्रक्रियायां दत्तमस्ति तदेव अस्माभिः गृह्यते अन्य उदाहरणम् अस्ति यदि वयं किञ्चित् ऋणं वयं स्वीकृतवन्तः तत् अस्माभिः प्रतिदास्यम् एव यदि न प्रतिदास्यामः तस्य यत् परिमाणम् अस्ति तत् अपि अस्माभिः एव भोक्तव्यं भवति किन्तु यथा अत्र दत्तमस्ति इति अहं न अवगच्छामि पञ्च रूप्यकाणि एकं दिने इति दातव्यं ऋणं प्रति इति अस्ति वा किम् अत्र दत्तमस्ति इति अवधेः विषयः एव अस्ति भगिनि अवधेः विषयः अस्ति यदि तत्र किञ्चित् इन्स्टाल्मेण्ट् रूपेण दद्मः चेदपि सम्पूर्णतया दातुं शक्यते सम्पूर्णतया कथं न दातुं शक्यते न किन्तु अवधि इति केवलम् अवधेः परिवर्तनम् अस्ति तावदेव केवलम् अवधेः किन्तु अवधेः न्यूनीकरणं वा अधिककरणं तावदेव इदानीं कालस्य परिवर्तनं तावदेव कालस्य केवलं परिवर्तनं भवति किन्तु यत् अस्माभिः दातव्यं ऋणं यदि अधर्मः यत् अस्ति तेन तु दातव्यमेव भवति साधु तेन आमां तदेव अत्र विषयः अस्ति यद् दातव्यं तद् दातव्यमेव तस्य तत् न्यूनी न भवति इति किमपि करोमि किन्तु यत् दातव्यं तद् दातव्यमेव अपि इण्ट्रेस्ट् सहित दातव्यं भवति आमां तदस्ति तो इति एव अस्ति अस्माकं कर्मफलस्य
यत् परिमाणम् अस्ति तत् अस्माभिः एव भोक्तव्यं भवति। केन केऽपि प्रयासं कुर्मः तस्य यत् प्रभावः भवति अनेन किञ्चित् न्यूनं भवति प्रभावः, किन्तु सम्पूर्णतया तत् प्रभावः न अपगच्छति, केवलं मानसिकम् इति अवगच्छति। अपि यदि वयं लाटरी इति आप्नुमः इति अपि अस्माकं यत् कर्मफल अस्ति तस्य कारणे एव वयं प्राप्नुमः। लाटरी आप्नोति एकसमये अधिकराशि प्राप्नोति, किन्तु कोऽपि अन्यजन किञ्चित् न्यूनं राशि अधिकसमयपर्यन्तं प्राप्नोति इति एव भेदः अस्ति। इति नास्ति कारणं कि अहं यज्ञ कृतवान् वा दानं दत्तवान् वा किमपि ज्योतिषं यत् उक्तवान् तादृशी कृतवान् वा वस्तु आधारेण व्यवहारं परिवर्तवान्, अनेन मम लाटरी प्राप्य आगतम् इति नास्ति इति अस्ति। किञ्चित् एकेव। आमामाम्, इत्युक्ते अत्र किम् उक्तमिति चेत् अन्ततो गत्वा किं विषयः कः इति चेत् यद् कर्म कृतं तस्य फलम् अस्माभिः अवश्यम् अनुभोक्तव्यमेव, तस्य सम्पूर्णतया निवारणं न शक्यते। एतादृशगृहशान्त्या वा अन्यमार्गेण यथा नीलमणेः धारणं वा यत्किमपि भवतु, तेन वयं किं कर्तुं शक्नुमः, कालावधेः एव परिवर्तनं कर्तुं शक्नुमः, परन्तु सम्पूर्णतया कर्मफलस्य नाशं कर्तुं न शक्नुमः इति एव अत्र वार्ता अस्ति। यथा 100 रूप्यकाणि वयं स्वीकुर्मः चेत् तत्र एकेन दिनेन वयं प्रत्यर्पणं कर्तुं शक्नुमः, अथवा कालान्तरेण इन्स्टाल्मेण्ट् रूपेण अपि कर्तुं शक्नुमः, परन्तु एकवारमेव प्रत्यर्पणं कुर्मः तदानीम् अस्माकं क्लेशः भवति। यतोहि तत्र बहु सङ्घर्षः कर्तव्यः, यतोहि अस्माकं पार्श्वे धनं नास्ति इति कृत्वा एव ऋणं स्वीकृतम्, अतः एकवारमेव दातव्यं चेत् क्लेशः भवति। परन्तु किञ्चित् दद्मः चेत् तथापि सम्पूर्णतया अस्माभिः दातव्यं। तत्र किञ्चित् दद्मः चेदपि अस्माकं कश्चन क्लेशः तु भवति एव। एवं रीत्या गृहशान्तिद्वारा अवधेः परिवर्तनं भवितुम् अर्हति, सम्पूर्णतया कर्मफलस्य नाशः न भवितुम् अर्हति इत्येव अत्र वार्ता अस्ति। अस्तु, अग्रे गच्छति वा भगिनि? वस्तुतः भाग्यम् अथवा प्रतिक्रियाणां कर्मफलानाम् अनुभवः कदापि परिवर्तयितुं न शक्यते, केवलं प्रतिक्रियाणाम् अवधि एव परिवर्तयितुं शक्यते। अतः एव ये मुक्तिप्राप्ति अभिप्रायेण साधनां कुर्वन्ति ते शीघ्रमेव हर्षः दुःखं च सुखं वेदनां च अनुभवन्ति। अनेन ते अल्पे काले यथासम्भवं प्रतिक्रिया अनुभवं सम्पन्नं कुर्वन्ति। ये मोक्षकामिनः मुक्तेः ते अस्मिन् जीवने एव प्रतिक्रियाणाम् अनुभवम् इच्छन्ति, अतः ते स्वेच्छा सम्भाव्य प्रतिक्रियानुसारेण संस्कारैः शीघ्रमेव सर्वम् अनुभवन्ति। अनेन भविष्यजीवने किमपि न अवशिष्टं भवति, ते च प्रकृतिबन्धनात् मुक्तिं प्राप्नुवन्ति। तो इति अस्ति अत्र दत्तमस्ति, यदि वयं कर्मफलस्य अनुभव स्वीकुर्मः तस्य हर्षभावेन एव स्वीकृत्य वयं
हर्षभावेन न किन्तु इति स्वीकुर्मः तत् अस्माभिः यद् दुःखम् अस्ति तस्य दुःखस्य न्यूनीभवति अपि सुखस्य वेदना यत् अस्ति यत् वयम् इति यः मुक्ति इच्छति सः किमपि यत् संस्कार अस्ति संस्कारेण तस्य जन्म इदानीं यत् प्रारब्धः अस्ति तत् प्रारब्धस्य सः इति अपोजिशन् न करोति इति भवति सः स्वीकारं करोति यत् तस्य प्रारब्धः अस्ति प्रारब्धे व्याधि अस्ति दुःख अस्ति वा धनस्य कष्टम् अस्ति किमपि अस्ति तत् स्वीकरोति यस्य प्रभु इच्छा एव कृत्य तस्य साधना इति साधना न्यत्य जति साधनायां पूर्णतया स्य पालनं करोति साधना इति इच्छति शीघ्रमेव मम सर्वे संस्कारः मुक्ति यदि प्राप्नोमि तदा एव अहम् अग्रे ईश्वरं प्रति गन्तुं शक्नोमि इति भावनायाः सः तस्य जीवनं चालयति इति अस्ति तत् भविष्ये कोऽपि अवशिष्ट संस्कारः न भवेत् अपि यत् इदानीं कर्म करोति तस्य अपि कर्मफल न तस्य कर्मफल अपि न भवेत् इति तस्य प्रयासः भवति इदानीं मोक्षप्राप्तिं कृते इति अस्ति अत्र साधु। आम् समीचीनं भगिनि। इत्युक्ते यथा अस्माभिः अत्र एतावता उक्तं गृहशान्त्या वा अथवा तत्र अन्यमार्गेण तन्त्रमार्गेण वा तत्र पाषाणखण्डस्य ग्रहणे नीलमणेः धारणेन वा अथवा भिन्नभिन्नमार्गेण जनाः प्रयत्नं कुर्वन्ति कर्मफलानां भोगस्य परिवर्तनं कथं कर्तुं शक्यते कर्मफलानां नाशार्थं प्रयत्नं जनाः क्रियन्ते तर्हि प्रयत्नः क्रियते जनैः तर्हि अत्र किं भवति इति चेत् तथापि एतादृशकर्मफलानां नाशः न शक्यते संस्काराणां नाशः न शक्यते प्रकृतेः नियमानुगुणं सर्वं प्रचलति तर्हि अत्र किम् उक्तम् इति चेत् ये जनाः मुक्तिमार्गे सन्ति साधनां कुर्वन्ति तेषां कृते किं भवति इति चेत् प्रारब्धकर्म यदस्ति तस्य झटिति नाशः भवति ते शीघ्रमेव दुःखं सुखं यत् सर्वम् अनुभवन्ति अल्पकाले एव संस्काराणां नाशः भवति अतः तेषाम् अग्रगतिः अपि सुलभेन अग्रगतिः अपि भवति तर्हि सामान्यतया किं भवति इति चेत् यद् कर्म अस्माभिः कृतम् अस्मिन् जन्मनि अपि च पूर्वजन्मनि येषां संस्काराणां नाशः न जातः चेत् तर्हि अस्माकं पुनर्जन्म भवति तर्हि अग्रिमजन्मनि तादृशसन्दर्भे तादृशपरिस्थितौ अस्माकं जन्म भवति यत्र एतादृशसंस्काराणाम् अभुक्तसंस्काराणां व्यक्तीकरणार्थं सम्भवः अस्ति व्यक्तीकरणार्थं परिस्थितिः सम्यक् अस्ति तादृशसन्दर्भे एव अस्माकं जन्म भवति परन्तु यदा कोऽपि मनुष्यः साधनां करोति यस्य मनः परमात्मनि विलीनः अस्ति सः परमात्मानं प्राप्तुं प्रयत्नं करोति अग्रगतिम् अपि प्राप्नोति तर्हि तस्य कृते किं भवति इति चेत् पूर्वजन्मनि ये संस्काराः सङ्गृहीताः तेषाम् अस्मिन् जन्मनि एव तेषां सर्वेषां संस्काराणां नाशः भवति तदेव दग्धबीजावस्था इति वदन्ति तत्र संस्काराणां सम्पूर्णतया दहनं भवति इति अत्र उक्तं तर्हि संस्काराणां नाशार्थम् एकः एव मार्गः अस्ति साधनामार्गः अनेन संस्काराणां दहनं झटिति भवति अतः ये जनाः योगनिष्ठजीवने व्यस्ताः सन्ति ये जनाः जनसेवां कुर्वन्ति अनन्तरं साधनामपि कुर्वन्ति तर्हि तेषां कृते
मनःशुद्धिः झटिति भवति, अपि च पूर्वजन्मसंस्काराणां नाशः अपि शीघ्ररूपेण भवति। भगिनी कथं वदामः यत् प्रारब्ध अस्ति तस्य प्रति रियाक्टिव् न भवति, अतः संस्कृते कथं वदामि? Some people are very reactive to their destiny, whatever they get it, and that's how they get more and more karma, and then again agami karma they develop. इत्युक्ते रियाक्टिव् इत्युक्ते यदि तत्र अहमेव कर्ता अहमेव भोक्ता इति चिन्तयामः चेत् तदानीं तत्र पुनः कर्म पुनः संस्काराः जायन्ते खलु। यावत्पर्यन्तं पृथक् अस्तित्वम् अस्ति, अहं भिन्नः अस्मि इति पृथक् अस्तित्वम् अस्ति, तावत्पर्यन्तं संस्काराः जायन्ते इति एव प्रश्नः वा भगिनि? Like suppose for example, I know one of my friends who got a stroke, and she got a second stroke, and now she is so depressed and she keeps saying, I want to die, I don't want to do anything. So she keeps crying. So it's like it's a reactive to your destiny, right? Whatever destiny you have. So you accept it, and then yes, whatever I have it, I will take it, and then let my karma get over. So that reactive, how would you say that? That's the reactive. No, to accept the karma, you're saying? Not accepting the destiny as it is. Yeah. तत्र भाग्यस्य स्वीकारः अथवा संस्काराणां स्वीकारः खलु। स्वीकारः इत्युक्ते तत्र स्वीकारं विना तत्र मार्गः नास्ति। अस्माभिः स्वीकर्तव्यमेव, भोगः एव भवति, परन्तु तत्र कथं भोक्तव्यं, कर्मफलानां भोगः कथं कर्तव्यम् इति चेत् यदा इत्युक्ते यः मनुष्यः आध्यात्मिकजीवने प्रविष्टः तस्य कृते तु सः कर्ता नास्ति, सः भोक्ता। शरीर एव अहं भोक्ता नास्मि, किन्तु शरीर एव भोगं प्राप्नोति इति अस्ति सा। इत्युक्ते यत्किमपि जायते तत्तु अहं परमात्मनः यन्त्रम् अस्मि इति तादृशभावः भवति यः आध्यात्मिकजीवने अस्ति। तस्य कृते दुःखं नास्ति, सुखं नास्ति, यतोहि सः जानाति एतत् सर्वं तु परमपुरुषस्य लीला अस्ति इति कृत्वा सः सर्वं इत्युक्ते तत्र तस्य मनसि सुखं वा खेदं वा न भवति। परन्तु यः मनुष्यः आध्यात्मिकजीवने नास्ति, सः एतावता स चिन्तयति सः एव कर्ता, सः एव भोक्ता इति एवं रीत्या चिन्तयति, तदानीं तस्य कृते दुःखं सुखं सर्वं भवति। यथा अन्य विषयस्य कृते दुःखं सुखं भवति, एवं रीत्या व्याधिः भवति चेदपि दुःखं भवति खलु। व्याधिः भवति चेत् दुःखं भवति। तदानीं तत्र इत्युक्ते तादृश अवस्थायां कोऽपि मनुष्यः एवं वक्तुं शक्नोति, मम व्याधिः अस्ति, अहम् इतः अग्रे लोके जीवितुं न इच्छामि, मम मरणं भवतु, मम मुक्तिः भवतु, अहं जीवितुं न इच्छामि। एतादृशभक्तिः अपि सात्विकी भक्तिः इति वक्तुं शक्नुमः, यथा अस्माभिः दृष्टं पूर्वम्। इत्युक्ते मम शरीरे शक्तिः नास्ति, तत्र लोके यः भोगः अस्ति तादृशभोगस्य अनुभवार्थं मम शरीरे शक्तिः नास्ति, अतः इतः अग्रे मम जीवनमेव मास्तु, मम मरणं भवतु, मम मुक्तिः भवतु इति सः प्रार्थयति। तर्हि तादृशभक्तिः सात्विकी भक्तिः, तदपि वास्तविकी भक्तिः नास्ति खलु। तदपि वास्तविकी भक्तिः नास्ति। इत्युक्ते दुःखम् अस्ति तस्य मनसि, एतावता अहं किमपि न कर्तुं शक्नोमि, लोके जनाः सम्यक्तया जीवन्ति, सुखम् अनुभवन्ति, अहं सुखं न अनुभोक्तुं न शक्नोमि, अतः तस्य मनसि खेदः अस्ति, दुःखम् अस्ति। अतः सः प्रार्थनां करोति, तत्र सः परमात्मानं प्रति वदति, हे परमात्मा, अहं मुक्तिम् इच्छामि। किमर्थम् इच्छामि इति चेत् यतोहि भोगं कर्तुं न शक्नोमि। सः परमात्मा अस्ति इति अङ्गीकरोति। अनन्तरं वदति, हे परमात्मा, भवान् अस्ति, अहम् इतः अग्रे भोगं कर्तुं न शक्नोमि, अतः अहं मुक्तिम् इच्छामि इति सः प्रार्थयति। इति एतादृशभक्तिः सात्विकी भक्तिः अस्ति। अस्तु, एतादृशभक्तिः अपि वास्तविकी भक्तिः नास्ति खलु। अस्तु इति वा प्रश्नः भवत्याः? कथं सात्विकी भवति एषा भक्ति इत्युक्ते सः मुक्तिम् इच्छति खलु, सः मुक्तिम् इच्छति, अहं जीवितुं न इच्छामि, अहं शरीरस्य मुक्तिम् इच्छति, न तु न तद् न जानामि। शरीरस्य मुक्तिम् इच्छति वा, अहं मुक्तिम् इच्छामि, अहं लोके जीवितुं न इच्छामि, अहं मुक्तिम् इच्छामि इति सः वदति खलु।
मुक्तिः इत्युक्ते शरीरस्य मुक्तिः भवतु इति अहम् इदानीं अधिकं सहतुं न शक्नोमि इति तस्य अहम् इतः अग्रे सोढुं न शक्नोमि, लोके भोगं कर्तुं न शक्नोमि इति कृत्वा मम मुक्तिः भवतु इति सः प्रार्थनां करोति। हे परमात्मा मम मुक्तिः भवतु इति प्रार्थनां करोति। शरीरात् मुक्तिः वा तत्र सः न जानाति, सः केवलं वदति मम मुक्तिः भवतु इति सः वदति। अस्तु इति तत्र प्रार्थना, तत्रापि भक्तिः अस्ति खलु, परमात्मा अस्ति इति अङ्गीकरोति, अनन्तरं सः एवं वदति मम मुक्तिः भवतु इति वदति। एतादृशभक्तिः अपि उच्चभक्तिः नास्ति, यतोहि सः किमर्थम् एवं वदति, परमात्मानं प्राप्तुं सः न वदति एवं, सः लोके जीवितुं न इच्छति इति कृत्वा एवं वदति। अतः एतादृशभक्तिः अपि समीचीना भक्तिः नास्ति, तत्र केवला भक्तिः एव समीचीना भक्तिः। केवला भक्तिः इत्युक्ते अहं किमपि न इच्छामि, केवला भक्तिः इत्युक्ते अहं किमपि न इच्छामि, अहं केवलं परमात्मानम् इच्छामि, तावदेव, अन्यत् किमपि न इच्छामि। लोके यत्किमपि भवतु तस्य इच्छा नास्ति। अस्तु, किन्तु राजसिकभक्तिः भवेत्, किमर्थं चेत् कामः अस्ति इति कृत्वा। कामः अस्ति चेत् राजसिकी भक्तिः, सत्यं। कामः लोकविषयाणां प्रति कामः अस्ति, मम पुत्रः भवतु, मम धनं भवतु, मम एतद् भवतु तद् भवतु इति एतादृश प्रार्थना यदा भवति तत्तु राजसिकी भक्तिः अस्ति। तामसिकी भक्तिः इत्युक्ते मम शत्रुः यः अस्ति तस्य मरणं भवतु इति यदा तत्र सः वदति, हे परमात्मा मम यः शत्रुः अस्ति तस्य मरणं भवतु इति सः प्रार्थनां करोति, तदानीं तत्तु तामसिकी भक्तिः। अस्तु, एतत् परिच्छेदं पठितवन्तः साधु? आमाम्, एतद् पठितवन्तः, अत्र स्पष्टमस्ति इति मन्ये। तर्हि अग्रे गच्छति वा? आमां। केचन मन्यन्ते यत् अशुभकर्मभिः सङ्गृहीता ये परिणामाः सन्ति तेषां क्षतिपूर्ति वा प्रक्षालनं सत्कर्मभिः अर्जितेन सत्फलैः भवति इति। तेषां मते यदि दुष्कृतं सत्कर्म च समानं स्यात् तर्हि किमपि अवशिष्टं न भवेत् अनुभवार्थम्। एतत् न भवति न सम्भवति च। शुभाशुभानि सर्वाणि कर्माणि मनसि विकृतिं जनयन्ति इति पूर्वं दृष्टम्। मनसः सामान्यरूपं प्राप्तुं विकृतिः सामान्यविपरीतप्रतिक्रियाद्वारा निष्कासिता भवति। अथ दुष्कर्मभिः जन्याः विकृतिः सत्कर्मभिः दूरीकर्तुं न शक्यते, यतः तानि केवलं मनसि अधिकं विकृतिं जनयन्ति। प्रत्येकं कर्मणः स्वतन्त्रा समाना विपरीता च प्रतिक्रिया भवेत्। यदा प्रत्येकं विकृतिः स्वतन्त्रप्रतिक्रियाद्वारा निष्कासिता भवति तदा शुभ अशुभकर्मणां परिणामाः पृथक् पृथक् अनुभोक्तव्याः भवन्ति। अतः दुष्टकर्मभ्यः ये दुष्टपरिणामाः उत्पन्नाः भवन्ति तेभ्यः परिणामेभ्यः यद् दुःखं जायते तद् दुःखं सत्कर्मफलानां साहाय्येन परिहर्तुं न शक्यते। दुष्कृतानां दुष्परिणामाः सत्कर्मणां च सत्परिणामाः अस्माभिः पृथक् पृथक् अनुभोक्तव्याः भवन्ति। एतत् एव प्रकृतेः नियमः। केवलं मन्यन्ते अशुभकर्मभिः सङ्गृहीता ये परिणामाः सन्ति तेषां क्षतिपूर्ति वा प्रक्षालनं सत्कर्मभिः अर्जितेन सत्फलैः भवति इति। यदि कोऽपि अशुभकर्म करोति तेषां यत् सङ्ग्रहं भवति अशुभकर्मणां तस्य परिणामं यत् भवति तस्य क्षतिपूर्ति वा प्रक्षालं सत्कर्मभिः तस्य यत् निवृत्ति निवारणम् इच्छति इति कृते सत्कर्मभिः
यदि इति प्रायश्चित् कृत्वा वा तस्य अशुभकर्म शुभं सत्कर्म दुष्कर्म कर्मणि इति परिवर्तति तो अनेन तस्य फलं सत्फलम् आगच्छति दुष्फलं न भवति इति अस्ति साधु इत्युक्ते तत्र सत्कर्म the good deeds and bad deeds are in two different buckets. You can't offset one against the other. No, but if you have done a bad before and now you realize that I have done bad, so now you try to change it, right? Satkarma be that will be new karma. Here we are talking about the past karma. Yad purvam kritam tat satkarma va bhavatu ashubha karma va bhavatu सत्कर्म कर्मणा अशुभकर्मणः नाशः न भवितुम् अर्हति. अस्तु अस्तु ओके. यत् फलं पूर्वम् अस्ति तत् भोक्तव्यम् एव भवति, सत्कर्मणः इत्यस्य परिवर्तनं न भवति इति अस्ति. आमाम् अस्तु अस्तु. तेषां मते यदि दुष्कृतं सत्कर्म च समानं स्यात् तर्हि किमपि अवशिष्टं न भवेत् अनुभव अर्थम्. अहं चिन्तितवती दुष्कृतं सत्कर्म इति समानं स्यात् इति भवती ये जनाः मोक्षं प्रति प्रचलन्ति साधु तेषां स्थितिः एक जीवन्मुक्त पुरुषः अस्ति तस्य विषये न वदति. अत्र तस्य विषये न वदति. अत्र तु भ्रम आगच्छति मम मनसि किम् अस्ति अत्र. No, it is not. See, if somebody has like 10 units of papa and 10 units of punya, it is not like 10 units both will get offset and you don't have any karma phala. It's not like that. So, it's not like net zero. It's not like net zero. So if you have 10 units of papa, for the 10 units of papa you have to experience the dukkam. If you have 10 units of punya, you have to experience the sukham for the 10 units. It's not like that 10 and 10 get offset and you don't experience any sukha and dukkha. अस्तु अस्तु. तो तेषां द्वयोः यत् फलम् अस्ति तत् आगच्छति अस्माकं इत्युक्ते पूर्वं किमपि पापकर्म कृतं केनचित्, तर्हि सः चिन्तयति इदानीं मया चौर्यकार्यं कृतं, तर्हि इतः अग्रे अहं किञ्चित् पुण्यकार्यं करोमि, तेन पूर्वं कृतं पापकार्यं नष्टं भवति इति तथा नास्ति. अस्तु ओके. एतत् न भवति न सम्भवति. अस्तु. प्रत्येकं कर्म स्वतन्त्रम् अस्ति. कर्मफलमपि स्वतन्त्रं. दुष्कृतकर्म अस्ति वा सत्कर्म अस्ति, द्वयोः फलम् अस्मिन् जन्मनि एव भोक्तव्यं भवति, दुःखेन वा सुखेन आगच्छति इति अस्ति. शुभ अशुभानि सर्वाणि कर्माणि मनसि विकृतिं जनयन्ति इति पूर्वं दृष्टं. यदि कर्म शुभ अस्ति वा अशुभः अस्ति, मनसि विकृति तो भवति एव द्वयोः कर्मणा सह इति अस्ति. मनसः सामान्यं रूपं प्राप्तुं विकृति सामान्यविपरीतप्रतिक्रियाद्वारा निष्कासिता भवति. विकृति किमस्ति अत्र? एतत् न शुभ इत्युक्ते वयं दृष्टवन्तः खलु, मनः तु जतुकन्दुकम् इव अस्ति, लैक् अ रब्बर् बाल्. यदा कर्म कुर्मः, देर् इस्, जस्ट् फार् अवर् अण्डर्स्टाण्डिङ्ग्, यदा कर्म कुर्मः देर् इस् अ डिप्रेशन् इन् द बाल्, right, and the karma phala is bringing the depression back to the original state. तर्हि शुभकर्म वा भवतु अशुभकर्म वा भवतु मनसि विकारः जायते. तर्हि कर्मफलं किमर्थं प्रकृत्या एतादृशं किमर्थं प्रकृत्या नियमः कृतः इति चेत्, तर्हि कर्मफलद्वारा तत्र मनः पूर्वावस्थां प्राप्नोति. The depression gets back to the original shape. मनसः सामान्यरूपं प्राप्तुं विकृतिः समानविपरीतप्रतिक्रियाद्वारा निष्कासिता भवति. By an opposite reaction, that depression gets removed.
right? Every action has an opposite reaction, and by that reaction, by that karma pala, that depression in the ball gets removed and the mind comes back to the original shape. It means karma phala परिणाम अस्ति तत् फलम् अहं सहामि तस्य यदि पूर्ति भवति कर्मफलस्य तदनन्तरं पुनः समानस्थितिः आगच्छति इति प्रकृतेः नियमः इति एवं रीत्या तत्र मनसः अधोगतिः उपरि गमनम् इति तु वयं जानीमः खलु कदाचित् उपरि गच्छति कदाचित् अधोभागे गच्छति कदाचित् बहु बहु अधोभागे अपि गच्छति तत्तु तत्र कर्मफलस्य प्रभावः एव तत्र कदाचित् उपरि गच्छति तत्र यदा कर्म कुर्मः तदानीं मनसि परिवर्तनं जायते तत्र यदा संस्काराणां भोगः भवति यदा कर्म कुर्मः तदानीं संस्कारः जायते संस्कारस्य भोगः कर्मफलरूपेण भवति तत्तु अस्मिन् जन्मनि भवितुमर्हति वा अग्रिमजन्मनि भवितुमर्हति यावत्पर्यन्तं कर्मफलस्य भोगः न भवति तादृशसंस्कारस्य नाशः न भवति तदानीं किं भवति इति चेत् मनः पुनः पूर्व अवस्थां न प्राप्नोति इट् डजन्ट् कम् बेक् टु ओरिजिनल् स्टेट् ओके अस्तु अतः दुष्कर्मभिः जन्या विकृतिः सत्कर्मभिः दूरीकर्तुं न शक्यते यतः तानि केवलं मनसि अधिकं विकृतिः जनयन्ति इति यथा वयम् इदानीम् उक्तवन्तः यदि कर्म कृतमस्ति तस्य यत् विकृति मनसि भवति तत् कारणेन किमपि शारीरिकं वा मानसिक वा बुद्ध्याः किमपि यत् विकारः आगच्छति तत् तो भवति एव यावत् पर्यन्तं तस्य कर्म प्रतिक्रियायाः परिमाणं न पूर्ति भवति तावत् पर्यन्तं विकृति भवति यदि विकृति इति अपगच्छति पूर्ति भवति तत् विकृति वयं कर्मणः न परिवर्तुं शक्नुमः तत् समान एव यत् वयं पूर्वम् उक्तवन्तः इति अस्ति सत्कर्मणा दुष्कर्मणः विकृति न परिवर्तुं शक्नुमः इति अस्ति प्रत्येकं कर्मणः स्वतन्त्रा समान विपरीता च प्रतिक्रिया भवेत् प्रत्येककर्मस्य स्वतन्त्रतया तस्य एव यत् फलं भवति तस्य अनुसारेण मनसि विकृतिः आगच्छति यदि विकृति दुःखेन भवे सुखेन किमपि इति भवति यदा प्रत्येकं विकृति स्वतन्त्र प्रतिक्रियाद्वारा निष्कासिता भवति तदा शुभाशुभकर्मणां परिणामाः पृथक् पृथक् अनुभोक्तव्या भवन्ति तो कर्मणः स्वतन्त्रतया तस्य विकृतिः आगच्छति तस्य परिमाणम् अपि स्वतन्त्रतया भोक्तव्यं भवति किन्तु इति यदि दुःख अस्ति असुख विकृति कापि अस्ति तस्य अस्माकं न्यूट्रल् इफेक्ट् we should be neutral to that, right? इति अस्माकं रियाक्षन् भवेत् अतः दुष्टकर्मभ्यः ये दुष्परिणामाः उत्पन्नाः भवन्ति तेभ्यः परिणामेभ्यः यतः दुःखं जायते तद् दुःखं सत्कर्मफलानां साहाय्येन परिहर्तुं न शक्यते पुनः स एव विचारः दत्तमस्ति दुष्कर्मणे कर्मणा वयं कर्मणेभ्यः न परिवर्तुं शक्नुमः यत् दुष्कर्मणा फल इति भोक्तव्यम् एव भवति इति परिहर्तुं न शक्यते दुष्कृतानां दुष्परिणामाः सत्कर्मणां सत्परिणामाः अस्माभिः पृथक् पृथक् अनुभोक्तव्या भवन्ति एतत् एव प्रकृतेः नियमः यः कर्म कीदृशकर्म मनुष्य करोति दुष्कर्म वा सत्कर्म तस्य अनुसारेण तस्य परिणामं प्राप्नोति इति सत्कर्मणः फल
समीचीनं भवति दुष्कर्मफल दुष्टं भवति इति अस्ति। आमां समीचीनं भगिनि इति एव अस्ति तत्र। अत्र विचारः सरलः एव विचारः अस्ति। तर्हि यत् कर्म अस्माभिः क्रियते तस्य संस्काराः भवन्ति। संस्कारस्य भोगः कर्मफलरूपेण भवति, अस्मिन् जन्मनि वा भवति अथवा अग्रिमजन्मनि अथवा अग्रिमजन्मसु। तर्हि तत्र यद् कर्म कृतं तस्य कर्मफलं पुण्यरूपेण वा पापरूपेण वा भवति, तयोः आफ्सेट् न भवति। पुण्यरूपेण कर्मफलम् अस्ति चेत् तस्य भोगः तत्र पुण्यरूपेण अस्माभिः अनुभोक्तव्यं। पापरूपेण कर्म कृतं चेत् तस्य कर्मफलं पापरूपेण तत्र पापकर्मफलं दुःखरूपेण अस्माभिः अनुभोक्तव्यं। तर्हि तयोः आफ्सेट् कर्तुं न शक्नुमः इति एव विषयः अस्ति तत्र। जनाः एवं चिन्तयन्ति यद् इदानीं मया कर्म कृतम्, अतः इदानीं किञ्चित् कालानन्तरम् अहं पुण्यकर्म करोमि येन पापकर्मस्य नाशः भवति इति ते चिन्तयन्ति। तथा नास्ति, वस्तुतः तथा नास्ति। यत् कर्म कृतं तस्य भोगः अस्माभिः अवश्यं कर्तव्यम्, अवश्यं भवति इति अस्ति। अत्र स्थगनं कुर्मः भगिनि। अस्तु भगिनि। भगिनी अग्रिमे सप्ताहे अहं न जानामि आगतुं शक्नोमि वा न इति। ओके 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 14 तर्हि सूचयामि। अस्तु सूचयतु। प्रायः 8:30 तक अहं किन्तु न जानामि। वदतु, सूचयतु भगिनि, सूचयतु। आम् अस्तु ओके अस्तु अस्तु। तर्हि धन्यवादः, नमस्कारः। नमस्कारः। हरि ओम् महोदय, धन्यवादः। एकवारं धन्यवादः। पशुपतिः इति सन्देशमेकं प्रेषयति किम्? आमां प्रेषयामि। पशुपति इति सन्देशं किं, कीदृशसन्देशः? पशुपतिः इत्युक्ते किम् इति साधकरूपेण ओके ओके महादेवः इति। पशुपति तो शिवस्य नाम एव अस्ति न? पशुपति महादेवस्य नाम एव, शिवस्य नाम एव। पशुपतिः, वीरेश्वरः, महादेवः, एतत् सर्वं परमेश्वरस्य नाम। अस्तु अस्तु तर्हि धन्यवादः, नमस्कारः।